ओम नमस्त्वां वाचमकुन्देन्दुरुचिषां कदम्बमालां बिभ्राणां आपादतललम्बिनीं ह्यः अस्माभिः नवः श्लोकः विचारितः। जी। त्रैरूप्यधीरतिरहस्यतमं गुरूणां जी। आरादिषु प्राकृत पार्थिव प्राकृतं महीय अंडात् बुद्धिः तेषु च तेषु अंडेषु च जाग्रत स्वप्न सुषुप्ति अवस्थादीनां मनवयः गुरूणां जी। रहस्यतमं नाम एकस्य अत्यधिकं ध्वनिं करोति। हाँ दिवाकर जी, जी हाँ। आवाज आ रही है उससे। मेरे हाँ, कैसे आ रही? जो है कहीं यू लूज तो नहीं है? इदानीं कश्चित् इलेक्ट्रानिक् उपकरणं सन्निहितं भवति। हाँ, पास में कोई और रखा है क्या, कोई इलेक्ट्रॉनिक आइटम? तदानीं लैपटॉप है। तर्हि हाँ, तो इसलिए वो करता है, उसको अच्छा। दूर कर दीजिए। थोड़ा दूरी पे रोज रहता है वैसे तो। हाँ, बिन्दुद्वये विशति सर्ग तथैव बिन्दुदये विशति सर्ग इमं तथैव सर्गोदये तमतसो पिपदे तदन्तः सर्गोदये सर्गोदये तथमसो पिपदे तदन्तः कः स्यात् हकार हृदि लश्च वकार गर्भे कः स्याद्भकार स्याद्धकार हृदि लश्च गर्भे भकार गर्भे बाह्ये तु चित्त प्रकृति सर्गमुखे विभक्ता बाह्ये तु चित् बाह्ये तु प्रकृति चित्त सर्ग मुखे प्रकृति सर्ग विभक्ता। मुखे विभक्ता इति आसीत् समझना। आसीतन्तः पदं भवति तच्चतुरङ्गमैक्यात् अन्तः पदं भवति तच्चतुरङ्गमैक्यात् चित्चैत्ययोः करुणसीमन्यपि भावितैक्यम् चिच्चैत्ययोः चैत्योः अत्र करुणसीमन्यभिभावैक्यम् भावितैक्यम् चैत्ययोः पञ्चाङ्गकं भवति बाह्यपदं प्रकृत्याम् पञ्चाङ्गकं पञ्चाङ्गकं भवति बाह्यपदप्रकृत्याम् बाह्यपदप्रकृत्याम् चिद्वह्निगर्भकुहरादथ निर्गतायाम् चिद्वन्निगर्भकुहरादथ निर्गतायाम् उत्तिच्चैत्यो एतावता प्रकृतिसर्गमुखे विभक्ताः इति जी। हकार लकार वकार गर्भे बाह्ये चेत् प्रकृतिसर्गमुखे विभक्ता अभ्यन्तरे अन्तः अन्तर्दशायां बिन्दुद्वये बिन्दुः सर्गे विशति सर्गोदये बिन्दुः तदन्तः पदे विसर्ग बिन्दुसर्गयोः एकैकस्य उदये सति अन्योन्य प्रवेशः नवमे श्लोके प्रोक्तम्। विसर्गस्य बिन्दुः पदस्य शब्दः विरम्य आयाति। एनमेव अर्थम् एकादशमेपि विशिनष्टि पुनः स्थूलन्यायेन पुनः पौनः पुण्येन आम्रेडनं यन्तः पदं भवति यत् चतुरङ्गमैक्यात् इति चेत् ऐक्यात् अन्तः पदं चतुरङ्गं भवति कर्णसीम्नि अपि भावितैक्यं यत् सीमा भवति तत्रापि ऐक्यं विभाव्य बाह्यम् अभ्यन्तरम् उभयात्मकं
और कर्णानां इमनि एवं विधः चतुरङ्गकम् अन्तः पदं चतुरङ्गं यस्य अवशिष्टं टीकायां विस्तरः वर्तते पञ्चाङ्गकं बाह्यपदं प्रकृत्यां चिदग्निगर्भकुहरादथ निर्गतायां चिदग्नि चिदग्निकुण्डसम्भूता इति नामसु वर्तते जी चिदग्निगर्भकुहरात् अथ या प्रकृतिः निर्गच्छति निर्गतायां प्रकृत्यां बाह्यपदं प्रकृत्यां पञ्चाङ्गकं भवति यानि पञ्चाङ्गकानि इति क्रियायाम् अत्रस्य वृत्तौ स्पष्टतया अंतरित्यादि तत् तस्मात् कारणात् बिन्दौ विसर्गनिलयनरूपात् हेतोः अन्तःपदं चतुरङ्गं भवति कुतः इति आह चिच्चैत्ययोरैक्यात् चित्तः चैत्यैकरसीकरणसामर्थ्यसम्भवात् चितः चैत्यैकरसीकरणसामर्थ्यसम्भवात् किं विधम् अन्तःपदं करणसीम्यपि भावितैक्यं विसर्गप्रमातुः सर्वव्यापिपदस्य उपलक्षणेन चिन्मज्जनेन बहिर्भासमाने करणत्रयपदेपि विभावितचिदैक्यम् विसर्गपदस्य कवर्ग हकार मज्जनेन उपलक्षणेन करणत्रयस्थानीय चवर्ग टवर्ग तवर्ग संकोचत्यागरूपाणां श श स्थान हकारे निमज्जनमेव इति विभाव्यम् इत्यर्थः ककार हकारयोः कंठ विसर्ग सामान्यात् कवर्ग हकार मज्जनेन उपलक्षणेन करणत्रयी स्थानीय चवर्ग टवर्ग तवर्ग संकोचित्यागरूपाणां शशसानां करणत्रयी मनबुद्धि अहंकार इति हृदयानां शशसानां अकारे निमज्जनम् एव इति विभाव्यम् इत्यर्थः एतावता करणस्य किं विधम् अन्तःपदम् इति तत्र स्वप्नखण्डं पुनः स्मर्यतां स्वप्नखण्डे यत् अस्माभिः शशसानां चवर्गस्य अन्तःकरणतया न यरलव तत्तु यरलवानाम् आसीत् शशसानाम् अकारे निमज्जनमेव अकारे निमज्जनमेव इति विभाव्यम् इत्यर्थः एवं भवति एतेषाम् अन्तःपदम् तेषां यद् बहिः स्फुरणेन शुद्धविद्यादिस्वरूपविवेचनं तत् हकारनिमज्जने सत्येव इति वेदितव्यम् ततश्च अभेदरूपं चित्पदम् एकाङ्गमेव शशसानां हकारनिमज्जनेन अदर्शने शुद्धविद्यास्वरूपं न विज्ञायते इति तद्विज्ञानाय हकारान्तर्गतानामेव तेषां बहिरवभासनम् इति वेदितव्यम् स्पष्टं तथा विसर्गस्पन्दे चिदुवन्निगर्भकुहरात् प्रकृत्यां विनिर्गतायां करणत्रयेण सह इत्यध्याहार्यम् बाह्यपदं पञ्चाङ्गकं भवति चैत्यस्य चित्पदं विना स्वरूपसिद्धेः तत्र अलुप्तेन चित्पदेन सह इत्यर्थः अलुप्तेन चित्पदेन सह पञ्चाङ्गकं भवति अस्य पूर्वम् अन्तापदे चतुरङ्गकं भवति जी बहिःपदे पञ्चाङ्गं भवति इदानीं शक्तिरूपस्य हकारस्य स्वरूपं विविच्य व्युत्पादयन् एतदुत्तरपदस्य लकारक्षकाररूप कूटाक्षरप्रतिपाद्यस्य शिवतत्त्वस्य स्वरूपम् अवबोधयति ज्ञानक्रियोन्मुखहकारमया द्वयेच्छा विश्रान्तिरन्तर्बहिर्मुखविश्रमात्मा
कूटाक्षरात्मतनुरेश वशिः सुषुप्तिः कूटाक्षरात्मतनुरेश शिवः सुषुप्तिः ये सुषुप्तिः वर्णव्यत्ययेन शिव वशिः शिवः भवति। जी हिंसकः हिंसः जी जी सिंहः कश्यपः पश्यकः जी पश्यकः कश्यपः भवति एवं वशिः शिवः भवति। कूटाक्षरात्मतनुरेश वशिः सुषुप्तिः कूटाक्षरात्मतने तनुरेश शिवः सुषुप्ति विश्रान्तिरेव सविकल्पकलाल्पगन्धा विश्रान्तिरेव सविकल्पकलाल्पगन्धा एवं अकारेण तो काम तो यहाँ रखना पड़ेगा ना कि हम 2 टाइम सामान तो टाइम यहाँ पे घर के अंदर मत आओ सामान आप लाए तो लकार शकार रूप कूटाक्षर प्रतिपादस्य शिवतत्वस्य सुषुप्तिः विश्रान्ति स्थानात्मकत्वम् अत्र विविच्यते। ज्ञानक्रियोन्मुख हकारमया द्वये च हकारः शक्तिः इति विश्रान्तिरन्तर अन्तः अबहिर्मुख विश्रमात्मा शिवः अबहिर्मुखः अर्थात अंतर्मुखः विश्रान्तिरन्तरः अंतरंगतया विश्रान्तिः अबहिर्मुखत्वं तादृशः विश्रम यस्य स आत्मा शिवः। कूटाक्षरात्मतनुरेश कूटाक्षर हकार क्षकारः लकार डकार क्षकारः लकार क्षकारयोः तत्र शिवविग्रहत्वम् इति अत्र प्रतिपादितम् अस्ति। कूटाक्षरात्मतनुरेश वशिः सुषुप्तिः विश्रान्तिरेव सविकल्पकलाल्पगन्धः शिवः सुषुप्त्यवस्था संबंधी शिवः विश्रान्तिरेव कूटाक्षरात् कूटाक्षरः अकार लकार डकार क्षकारः तनु शरीरं यस्य सः वशिः शिवः सुषुप्तिः दशा अभिमानी विश्रान्तिरेव। कथं विश्रान्तिः सविकल्पकलाल्पगन्धाः तस्मिन् सविकल्पानां कलानां गन्धः न्यूनं गन्धः भवति। एकान्ततः सदा अस्मिन् अवस्थायां सविकल्प कलाल्प अल्प इति निषेधार्थम् अर्थात् सविकल्प कलायाः तत्र गन्धः न भवति। अल्पगन्धः इति केवलं ये छन्दादि अनुरोधेन प्रोक्तं गन्धः न भवति इत्यस्य तात्पर्यम्। ज्ञाने इत्यादि ज्ञानक्रियोन्मुख हकारमया द्वयेच्छा विश्रान्तिः सदाशिव ईश्वरात्मकयोः ज्ञानक्रिययोः विषये उन्मुखः द्वय इच्छा ईश्वरात्मक द्वय इच्छा विश्रान्ति ज्ञानक्रिययोर्विषये उन्मुखः तदधिष्ठातृत्वाद् इत्यर्थः। अकारमया अद्वयेच्छा अकारमय अद्वयेच्छा प्रोक्तं शक्तिः शक्ति सदाशिव ईश्वरदशासु ज्ञानक्रिया इति द्वयो इति उभयं व्याप्नोति। अकारस्वरूपा अभेद अद्वयेच्छा अकारमय अद्वयेच्छा अकार प्रतिपाद्यते अकारस्वरूपत्वात् भेद इच्छायाम् आचरितम्। सैव इच्छा रूपाद विश्रान्तिः अत्र इच्छा एव अकार स्वरूपात् अभेद इच्छायाम् आचरितम् उपचरितम् इति वा अस्य अर्थः। सैव इच्छा विश्रान्ति रूपत्वात् विश्रान्ति सा एव इच्छा विश्रान्ति अयमर्थः या इयम् अयमर्थः येयम् अपरिच्छिन्न ज्ञानक्रिया येयम्
सदाशिवे सदाशिवे स्वरूप ज्ञान क्रियाकरणाधिष्ठात्री ज्ञान क्रिययोः कूटस्थ लक्षण कूटस्थ लक्षणेन अधिष्ठातृत्वेन इच्छा व्यपदेश विषया ज्ञान क्रिया कूटस्थत्वस्य एव इच्छा लक्षणत्वात् इच्छा स्वरूपिणी शक्ति तत्वम् एवं विधम उपरोक्त लक्षणं शक्ति तत्वम् इति आगमिकैर उद्बोध्यमाना द्वैत स्पृष्टिरहिताकार प्रतिपाद्या महाविश्रांतिः एतावता महाविश्रांतिः शक्ति तत्वस्य जी स्पष्टं सा एव शक्ति तत्वम् अन्तः पदे अबहिर्मुख विश्रमात्मा प्रपंचान अभिमुखा विश्रांति रूपा प्रपंच अनभिमुखा प्रपंच परांगमुखा सा एव अबहिर्मुखतया विश्रांति रूपा जी शक्तेः विश्रांतिं भुक्त्वा सा एव शक्तिः यदानीम् एक ध्यानम् विवर्तते सदा परमेश्वराकार ध्यानस्तिमितलोचनं जी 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 भगवत्याः पराम्बिकायाः ध्यानं वर्तते सा अन्तर्मुखतया शिवेन अविनाभावभूता ईषद् बहिर्मुखा सा सदाशिवेश्वरादिवस्थासु तादात्म्यापन्ना ज्ञानेच्छा क्रिया शक्ति इत्यादि रूपेण प्रस्फुरति किन्तु तस्याः अभेदपरत्वं तस्मिन् दशायाम् अपि यथावत् भवति सुषुप्तिरेव कूटाक्षरात्मतनुः विश्रांतिः सुषुप्तिरेव सुषुप्ति विश्रांतिः सुषुप्तिरेव स्वरूपानुभव मात्र विकल्प अत्र पुरा प्रोक्तम् अल्प विकल्प सविकल्प कलापगन्धः सविकल्प कलापः किं भवति तस्य गन्धः न्यूनं सविकल्प कलापगन्धः सविकल्प कलायाः अल्पगन्धः सविकल्पस्य ईदृशम् एव भवति यत् आत्मविश्रान्ति यथा तत् भाष्ये वार्तिके आगच्छति स्वात्मानमेवावीत स्वात्मानं जी स्वसंवेद्या तत् अत्र स्वप्रकाशात्मकत्वं और स्वसंविदाकारत्वम् इत्यनयोः स्वसंविदाकारत्वम् इति भगवता भाष्यकारेण यतो हि संविधि प्रत्यगात्मनि स्वपर संविद भेदाभावात् स्वस्मिन् स्वपर विद भेदाभावात् स्वस्मिन् तत्र स्वसंविदाकारत्वं न भवति अत्र आगमिकाः स्वसंविदाकारत्वं सूचयन्ति तत् स्वसंविदाकार स्वपर भेद सहिष्णुः यः किं भवति अल्पगन्धः तद् विकल्पः यस्य विकल्प सविकल्प कला अल्पगन्धः सविकल्प कला भवति स्वसंविदाकारतया अवस्था यद्यपि स्वभेदः तत्र न भवति प्रत्यगात्मनि परे तर्हि स्वपर इति यत् गन्धः किञ्चित् अल्पगन्धः तत्र अवशिष्यते इत्यपि सविकल्पगन्धः अत्र विकल्पः यत् आश्यानतां प्राप्तः विमर्शः अत्र विकल्पैः पदेन न निर्दिश्यते सुषुप्तिरेव कूटाक्षरात्मतनुः ढकारक्षकारयो उभय ऐक्यरूप कूटाक्षरात्मक निजस्वरूपः कृतप्रतिपाद्य इत्यर्थः एषः पठ्यतां एषः परोक्षानुभवगोचरः शिवः शिवतत्त्वं भवति इति शेषः अच्छा ल क्ष इत्यनयोः ऐक्येन यत् कूटाक्षरम् इति भवति तत् अपरोक्षानुभवगोचरः तदेव शिवतत्त्वम् अच्छा तदेव शिवतत्त्वम् जाग्रत्येव सम्भवन्ति यत्र जी कूटाक्षरात्मतनुः अर्थात् कूटाक्षर एव कूटाक्षरे तनुः शरीरं यस्य सः कूटाक्षरात्मक
अत्र ये यत्किमपि प्रतिपाद्यः तत्प्रतिपाद्य इत्यर्थः। जाग्रत्येव सम्भवन्ति सोमादि साधनता भाग्यवशात् स्वतः प्रवृत्ता वा काचित् सुषुप्ति विश्रान्तिः अंतर्मुखी चेत् शिवतत्वं भवति सैव बहिर्मुखी चेत् शक्तितत्वं भवति इति विवेकः। गज वृषभयोर आकृति विशेषाधिवत् एकस्मिन् आलेख्य विशेषे गज वृषभयोर आकृति विशेषवत् एकस्मिन्नेव वस्तुनि शिवशक्ति विभाग कल्पना भवति। कल्पनां कुर्मः इति महर्थमञ्जरीकारः। सा एव अन्तर्मुखतया शिवतत्त्वं भवति, सा एव ईषत् बहिर्मुखी तिसृक्षोन्मुखी इति वा शक्तितत्त्वं भवति इति विवेकः। मुख्यतस्तु शिवयोरविनाभावम् एव अभिप्रेतमस्ति। जी आन्तर्मुख जागृत सुषुप्ति विश्रांति रूपस्य शिवस्य यदि अंतर्मुख जागृत सुषुप्ति विश्रांति रूपस्य शिवस्य जड़ सुषुप्ति विश्रांति रूपायाः स्वरप्रतिपाद्यायाः शक्तेरिव जगत्कारणत्वेन तत्त्वजगद्बीजस्थितौचित्यं स्थिति औचित्यम् इति तदवस्थानं कूटाक्षररूपेण विभाव्यमानं व्युत्पादयति। इदानीं तद्विश्रान्ति जड़ सुषुप्ति इत्यस्य स्वरप्रतिपाद्यायाः सुषुप्ति अवस्था अस्माभिः सुषुप्तिखण्डे अधीतं। तस्य विश्रान्तिरूपायाः स्वरप्रतिपाद्यायाः शक्तिरिव जगत्कारणत्वं शिवस्यापि भवति। तत्त्वजगद्बीजस्थिति औचित्यम् इति तदवस्थानं कारणत्वेन तत्त्वजगद्बीजस्थिति स्थिति औचित्यम् इति तदवस्थानं शक्तिरिव शिवस्यापि भवति कूटाक्षररूपेण विभाव्यमानं व्युत्पादयति। इदानीम् अस्य ककार शकारयोः संयोगः लकार सकारयोः संयोगः इत्यनेन ये किमस्ति ज्ञानं द्वयाद्वयमयम् नास्त्यस्ति वेत्ति उदित संशय जागृति नास्त्यस्ति वेत्युदित संशय जागृतीयः नास्त्यस्ति वेत्युदित संशय जागृतीः तौ शिवे भवति जाग्रतभेदरूपम् तौ शिवे भवति जाग्रतभेदरूपम् ज्ञानक्रियात्मकतया प्रतिरूपभिन्नम् ज्ञानक्रियात्मकतया प्रतिरूपभिन्नम् एवं चतुर्विधमधिश्रितबीजमात्रम् एवं चतुर्विधमधिश्रितबीजमात्रम्। एते ककार डकार इत्यस्य और क्षकार इत्यस्य एकैकस्य संयुक्ताक्षरयोः एकैकस्य लकार सकार ककार शकार इत्यनयोः संयोगेन चतुरात्मकत्वं कथं भवति? चतुर्विधम अधिष्ठित बीजमात्रम एक बीजमात्रम चतुर्विधम अधिष्ठितम नास्त्यस्ति वा इति उदित संशय जागृति जागृति अवस्थायाम् अस्ति न वा इति संशयः उदेति। जागृत अवस्थायां किं प्रमेय बाहुल्यात् प्रमातृ विषये संभ्रमः भवति। सुप्तौ शिवे भवति जगदभेदरूपम्। सुप्तौ तत्र त्रिपुट्याः लयात् प्रमेय भेदश्च अवस्थानात् सुषुप्ति अवस्थायाम् अभेदरूपतया जगतः तत्त्वात्मकस्य जगतः अवस्थानं भवति। ज्ञानक्रियात्मकतया प्रतिरूपभिन्नं चतुर्विधम् अधिश्रित बीजमात्रं यः प्रतिरूपं जागृतावस्थायां स्वप्नावस्थायाम् अर्थात् भेददशायाम् अभेददशायां ज्ञानात्मकं क्रियात्मकं एवं द्विगुणितं कृत्वा चतुर्विधं भवति।
अधिश्रितम बीजमात्रं बीजमात्रं तत्र बीजावस्थामात्रम् एवं चतुर्विधम् अधिश्रितं भवति। इदानीम् अग्रिमेन अस्य सम्बन्धः ज्ञानं द्वयाद्वयमयं लसकाररूपम् सकाररूपम् तादृक्चकर्मकषकारमयं विदुस्तत् तादृक्चकर्मकषकारमयं विदुस्तत्। अत्र कषकार इति सकारः तालव्यः भवितव्यः। अच्छा सकार क्लिष्टं पुरः स्फुरितसद्वयकोटिलक्ष श्लिष्टं पुरः स्फुरितसद्वयकोटिलक्षम् रूपं परस्परगतं च समं च कूटम् रूपं परस्परगतं च समं च कूटम्। इदानीम् एक बीजस्य चतुर्विध अधिष्ठात्वम् इत्यस्य किं फलं किं हेतुः अस्य किं प्रयोजनम् अस्य प्रतिपादनेन इदानीम् अग्रे कथयति ज्ञानं द्वयमयं ज्ञानम् द्वयमयं ज्ञानं भवति जागृत अवस्थायाम् अद्वयं भवति सुषुप्त्यवस्थायां। तेषां प्रतिपाद्यं भवति लकारसकारः। लकारसकाराभ्यां लकारेण अद्वयं ज्ञानं सकारेण द्वयं ज्ञानं। तादृक्चकर्म ये लकारः यत् ये केवलं प्रातिशाख्येषु तु वर्तते जी तत्र ऋग्वेदीयानां काचित्सु शाखासु लकारस्य डकारोच्चारणं मङ्गलं तथा अग्निवीळे इति जी जी भवति। जी किन्तु अत्र अस्य संयुक्ताक्षरत्वेन केषां संयोगेन डकारः निष्पद्यते इत्यत्र विषये कश्चित् व्याकरणसूत्रं वर्तते। रामसलायी जी रामसलायी महाभाग आचर्द्वय मध्ये यदि लकारः तस्य डकारो भवति अचद्वये मध्ये इदं सूत्रं बलिवस्यारहस्ये आगतम् आसीत्। मया पठितं टीकायां बलिवस्यारहस्ये तु अचद्वय मध्ये लकारः डकारं भवति डकारः लकारो भवति। डकारः एषः डकारः किं संयुक्ताक्षरः मन्यते न वा? नहीं नास्ति। पूर्वमच् परमच् मध्ये यदि लकारः डकारः तस्य लकारो भवति। संयुक्ताक्षरः नास्ति सम्प्रदा। अत्र लकार सकारयोः जी संहतिः लकारः इति लिखितम् अस्ति। मन्ये काचित् प्राचीनवर्णोच्चारणशिक्षायाः जी जी इदानीं सिद्धस्वतन्त्रानन्दनाथस्य समये काचित् प्राचीन वर्णोच्चारणशिक्षणं कश्चित् व्याकरणं सूत्रं भविष्यति। भवन्मते ये प्रत्याहारादीनां पूर्व मातृकानां प्रत्याहाराणां पूर्ववर्तित्वं मन्यते यद्वा उत्तरवर्तित्वं? नहीं, मातृका तो पूर्वा है उस संप्रदा। अनादय मात्रासु केवलं क्रम परिवर्तनं क्रमस्य परिवर्तनं मातृका केवलं क्रमस्य अनादयः तत् लिखितम् अनादिमातृकाक्षराणां ततोपि येषां मातृकासम्बन्धी अस्य ग्रन्थस्य अपि पूर्ववर्तित्वमेव तावत् सूच्यते। भवतु न भुक्त्वा न नक्तं प्रब्रूयात् ब्रह्मराशिः इति लिखितमस्ति। न भुक्त्वा न नक्तं प्रब्रूयात् ब्रह्मराशिः इति ब्रह्मराशि जी जी ब्रह्म प्रतिपादका राशिः। केनचित् पूर्ववर्ती व्याकरण शब्दोच्चारण पद्धत्या लकार सकारयोर् संयुक्ताक्षर रूपं लकारः भवति इति सिद्धस्वतन्त्रानन्दनाथस्य मतम् अस्ति।
ज्ञानं च द्वयाद्वयमयं लसकाररूपं तादृक् च कर्म शकारमयं एवं भूते लकारे मिश्रिता ध्वनि आगच्छति, दकार लकारे मिश्रिता ध्वनि आगच्छति उच्चारणे। तादृक् च कर्म कषकारमयं विदुस्तत् च कषकारे तादृक् च कर्म एवमेव ज्ञानम् अद्वैज्ञानं लकारः द्वयज्ञानं लकारः जागृतावस्था सुषुप्त्यवस्था संबंधी अद्वयज्ञानं लकार सकाराभ्यां प्रतिपद्यते। एवमेव विधं कर्म द्वयात्मकं कर्म जागृतावस्था परः लकारेण अद्वयावस्था परकः कर्मः शकारेण सुषुप्त्यवस्था प्रतिपादित सुषुप्त्यवस्था संबंधी कर्म शकारेण एवं विदुस्तत् प्रकारेण प्रतिपाद्यते इति आगतम्। सद्वयकोटिलक्ष रूपं परस्परगतं च समं च कूटम् अनयोः क्रियाज्ञानयोः अर्थात् लकार सकारयोः ककार शकारयोः सृष्टार्थः यतु ज्ञानक्रिये प्रोक्तम् एक ज्ञानक्रिया इत्यनयोः भेदः नास्ति। तद्वत् भेद अभेद इत्यनयोः अपि शैवेषु भेदः न मन्यते। देवस्य शिवदृष्टि अध्ययनावसरे अस्माभिरधीतं यत् शिवस्य प्रभावात् परमेश्वरस्य चिदात्मनः शिवस्य अभावात् भेदेपि अभेदः भेदेपि भेदः तस्य प्रभावात् एवं भवति। तद्वदिहापि सृष्टं पुरा स्फुरित सद्वयकोटिलक्ष रूपं परस्परगतं समं च कूटम्। उभयोः सद्वयकोटि लकारक्षकार्यो रूपं यदि परस्परगतं च समं च कूटम्। ये समान अन्योन्य अनुगत्या तेषां सम्बत्वेन एतेषाम् अवस्थितिर्भवति। समं च कूटम् इति समं च कूटम् इत्यत्र समं च कूटम् कूटस्य लक्ष इत्यनयोः संयोगात् तादात्म्येन ये अत्र कश्चित् गुरुमुखागम विनस्य निषेधः वर्तते। यथा कूटाक्षराणि भवन्ति किं भवति येषां वशिन्यादि वाग्देवतानां कूटाक्षराणि भवन्ति। इतः पूर्वस्मिन् श्लोके आगतमासीत् लक्ष इत्यनयोः अभेदेन कूटाक्षरं भवति यत् अपरोक्षगोचरं भवति इति आसीत्। तद् अपरोक्ष जी जाते शिव स्थूल रूप कूटाक्षर व्यंग्यस्य शिव तत्वस्य अनुविश्रांति रूपदा भंग इति वेदितव्यम्। च इदानीम् अस्य टीका परिशील्यते, वृत्तिः परिशील्यते। जी इदानीं लकार सकार ककार शकार रूप वर्णचतुष्टये कादि स्पर्शकूटाक्षरस्य चतुर्विध जगद्बीज संसृष्टि रूपत्वं व्युत्पादयति ज्ञानम् इत्यादि। द्वयाद्वयमयं भेदाभेदात्मकं ज्ञानं लसकाररूपं भेदज्ञानं पदान्तः तवर्गे प्रकृतिप्रतिपादकः यो लकारः तस्यैव तत्पदाधिष्ठातृत्वात् तत्पदस्य ज्ञानपदत्वात् ज्ञानप्रमातृत्वं मनःप्रतिपादकस्य लकारस्य तद्व्याप्यत्वाभिमानदोषात् न ज्ञातृत्वोपपत्तिः तन्मूलरूपस्य वकारस्य च तथा ज्ञेयस्थानीयस्य यकारस्य च ज्ञातृत्वं नाशङ्कनीयम्। ज्ञेयवर्गस्य गन्धादेः सर्वत्र पृथिव्याद्यङ्गत्वात् प्रकृत्याकार पृथ्वीरूपस्य लकारस्य अन्तःपदे क्रियाप्रमात्रशङ्का न समुचिता। अतः लकारस्य ज्ञातृत्वं निश्चितं। शवर्गपदे अभेदज्ञानत्वं सदाशिवात्मनः सकारस्य निर्विवादं। तादृग् द्वयाद्वयमयं कर्म
च कषकार रूपम ककार शकार रूपम भेदक प्रक्रियापदे स्पर्शस्थले तवर्गस्य कवर्गव्याप्यत्वाभिमान दोषात् न कर्तृत्वम् अपितु कवर्गाधिष्ठातुः ककारस्य अभेदक्रियापदे शवर्गे ईश्वरात्मनः टकारस्य कर्तृत्वं स्फुटम् तदेतत् चतुष्कम् इदं तर्हि टवर्गे इति वर्तते अभेद ककारस्य अभेदक्रियापदे टवर्गे ईश्वरात्मनः टकारस्य कर्तृत्वं स्फुटम् तदेतत् चतुष्कम् इदं श्लिष्टं भेदज्ञानेन लकारेण अभेदज्ञानं सकारः भेदक्रिया ककारेण अभेदक्रिया शकारः भेदाभेदयोः अन्योन्यश्लिष्टता स्वभावात् श्लेषे च पुरस्फुरित सद्वय कोटि प्रमाया बलात् इति भावः श्लिष्टयोः अक्षरद्विकयोः सद्वय कोटि पुरस्फुरणे कीदृग्रूपमिति यातः आह ल क्ष रूपमिति लकार सकारयोः श्लेष भेदरूपस्य लकारस्य पुरस्फुरणे ल इति वर्णः स्यात् ज्ञाने जी ज्ञाने ज्ञानम् एकरस्य सकारस्य लकारे सामरस्यात् सकारयोग संभावित उच्छून भावः लकारः ळ इति श्रूयते सकार शकारयोः श्लेषे ककारस्य द्वैतरूपस्य पुरस्फुरणे क्रियायां क्रिया न सामरस्यं लभते इति क्षकारः स्यात् एतत् कूटं परस्परगतं क्रमात् परस्परेण व्याप्तं प्रथमं लकारेण सकारो व्याप्यते एतत् संस्थानं भेदसंसारबीजम् अनन्तरं सकारेण लकारः एतत् संस्थानम् अभेदसंसारबीजम् क्रियापदे च प्रथमं ककारेण शकारो व्याप्यते अनन्तरं शकारेण ककारः एतत् संस्थानकृतं भेदाभेदबीजत्वं पूर्ववत् समं च मध्यमपदे समव्याप्तिकत्वात् निष्पन्नं सत् भिदाभेद उभय विमिश्रेण बीजम् भेदसंसारबीजभूतेन संस्थानेन दृश्यमानस्य कूटस्य एवं संस्थानप्रक्रिया गुरुमुखात् पारंपर्यागत प्रतिभावद्भिः अनुसृता अस्य ये कथं सकार सकार शकारयोः अव्याप्तिकत्वं और सद एतेषां योः अकारस्य शकार लकारस्य सकारेण लकारेण एवं विधः या प्रक्रिया भवति चतुर्विधा तो कथं विधेयम् इति संस्थान प्रक्रिया गुरुमुखात् पारंपर्य आगत प्रतिभावद्भिः अन्येभ्यः केवलं पदवाक्यमात्रे निष्णातेभ्यः यद्वा शुष्कतर्क युक्तेभ्यः नानुसन्धेया यतो हि तेषां बोधगम्यः विषयः अस्ति जी गुरुमुखः तत्र वर्गस्य रहस्ये उन्मनी अवस्था गुरुमुख इति पदेन उच्यते वर्गस्य रहस्य आसीत् जी ज्ञात्वा गुरुवक्त्राब्जात् कृता पूजा महाफला गुरुवक्त्रम् इत्यनेन उन्मनी अवस्था एव अभिप्रेता शिष्यः भवति समनीस्थानीयः शिष्य श्रवणं गुरुवक्त्रं भवति उन्मनास्थानीयः एवमेव ये अन्येभ्यः दुर्बोधगम्यं नो चेत् साधारणया दृष्ट्या तु लकार लकारयोः संयोगेन ढकार निष्पत्तिः न सिद्ध्यति कथमपि संश्राहि महाभाग जी संपादक सकार लकारयोः और एतेषां संयोगेन ढकारस्य निष्पत्तिर्न भवति कयापि रीत्या तर्हि प्रोक्तं गुरुमुखात् पारंपर्यागत प्रतिभावद्भिः ये प्रतिभा ज्ञानवन्तः सन्ति तेभ्यः एव अनुसन्धेयः शिवतत्त्वपुञ्जकस्य शिवतत्त्वपुञ्जकस्य कूटस्य एकाक्षरत्वमेव
व्यङ्ग्यस्य शिवतत्त्वस्य एकत्वात् सास्नादिमत्व व्यङ्ग्यायाः जातेः शिवस्थूलरूपकूटाक्षरव्यङ्ग्यस्य शिवतत्त्वस्य न विश्रान्तिस्वरूपता भङ्गः इति वेदितव्यम्। इदानीं मकारादि क्षकारान्त दशाक्षररूपस्य प्रमातृपदस्य अष्टार त्रिकोण बिन्दुचक्रेषु सन्निवेशं व्युत्पादयति। एतावता ये तत्त्वानां रीत्या और वर्णानाम् अवस्थानां च समन्वयः कृतम्। इदानीम् एतेषाम् अस्य सर्वस्य श्रीचक्रे समन्वयः कथं भवति इतः अग्रे व्युत्पादयिष्यति। ज्ञानम् इत्यादि ज्ञानात्मजागर सुषुप्त्यवधि मकार ज्ञानात्मजागर सुषुप्त्यवधि मकार कूटात्मकौ पशुशिवौ गुणकोणबिन्दोः कूटात्मकौ पशुशिवौ गुणकोणबिन्दुः इष्टौ वशादि चतुरस्रयुगान्वयोत्था श्लिष्टौ वशादिचतुरस्य युगान्वयोत्थः नागास्ररश्मिगौ ननुसर्गबिन्दु नागास्त्ररश्म्युदरगौ ननुसर्गबिन्दु मकारः कूटात्मकः पशुशिवौ गुणकोणबिन्दोः गुणः त्रिकोणबिन्दोः अस्मिन् जागृत सुषुप्ति ज्ञानात्मक जागृत सुषुप्ति अवधि तथा सुषुप्ति स्वप्न सुषुप्ति जागृत अवस्थात्मकः मकारः त्रिकोणबिन्दौ पशुशिवात्मकतया अवस्थितिर्भवति। श्लिष्टौ वशादि चतुरस्रयुगान् वयोत्था चतुरस्रयुगम् अष्टारकोणे एतेषां श्लेषः भवति। नागः किं भवति? नागः चतुर्युगान्वयोत्थ नागाश्ररश्मिगौ। अत्र अस्मिन् क्रमे चतुरस्रभूपुरः भूपुरः अष्टकोणे अन्तर्भूतः। अस्माकं क्रमे तु चतुरस्रं बिन्दौ षोडशदले अष्टदलम् अष्टारे और चतुर्दशारः त्रिकोणे अष्ट चतुर्दशार दशारयुग्मयोः त्रिकोणे अन्तर्भावः भवति। अत्र चतुरस्र वशादि चतुरस्र वकार शकार यरलवश चतुरस्र युगान्वय उत्थ नागाश्र रश्मि अनुदरगौ वकारः शकारादयः वर्णाः वशादिभिः यश्चतुरस्रयुग्मं भवति। पृष्ठौ वशादि चतुरस्र वकार शकारयोः श्लेषेण चतुरस्रयुगान्वयोत्थ चतुरस्र इत्यस्य चतुरस्रद्वयम् अर्थात् अष्टारः चतुरस्रयुग अष्टार अनेन व्युत्थितं नागाश्र रश्मिगरगौ ननुसर्गबिन्दौ अष्टारकोणस्य अभ्यन्तरे येषाम् उदरे सर्ग विसर्गः बिन्दुश्च स्थितौ इति अस्य सरलः अन्वयः पदसन्धि। इदानीं टीकां पठ्यः। एवं ज्ञानात्मजागर सुषुप्त्यवधि ज्ञानात्मनोः जागरस्य सुषुप्तेश्च अवधि स्थानभूतौ अवधिस्थाने तिष्ठन्तौ इत्यर्थः। जागरः अन्तस्थप्रतिपाद्यः स्वप्नः तस्य अवधौ यकारप्रान्ते स्वप्नस्य प्रवृत्तिः प्रथमपदस्य जागृदाभिमुख्येन प्रवर्तमानत्वात् अवधि पदेन स्वप्नान्तं मे सौम्य विजानीहि षष्ठमे प्रपाठके वर्तते चान्दोग्ये स्वप्नान्तं मे सौम्य विजानीहि। तत्र अवधि नाम अन्तं जागृदादीनाम् अन्तं स्वप्नस्यापि अन्तम् अर्थात् सुषुप्ति पशुशिवौ त्रिकोणबिन्दुचक्रयोः सृष्टौ तदंतर पदत्वात् मकारस्य स्वप्नावधिस्थानत्वं ज्ञानसुषुप्तिः शकारवर्ण प्रतिपाद्य निर्विभेद जागृत स्वरूपं पदद्वयं
तस्यावधौ हकारोत्तरभागे क्षकारः निवृत्तिरूपायाः सुषुप्त्यभिमुखं प्रवर्तमानत्वात् चकारमारभ्य हकारे परिसमाप्तिः तदनन्तरपदत्वात् क्षकारस्य ज्ञानसुप्त्यवधिस्थानत्वम्। एवं ज्ञानजागर ज्ञानसुषुप्त्यवधीम् अवधि मकार कूटात्मकौ मकार कूटाक्षरस्वरूपौ पशुशिवौ गुणकोणबिन्दुवोः त्रिकोणबिन्दुचक्रयोः श्लिष्टौ त्रिकोणगर्भे बिन्दुः बिन्दुगर्भे त्रिकोणः इति जीवशिवयोः अन्योन्यव्याप्तिस्वभावत्वात् श्लेषः। भेदः त्रैगुण्यरूपः इति त्रिगुणावच्छिन्नस्य भेदप्रमातु जीवस्य त्रिकोणरूपता अभेदस्तु एकरूपः इति अभेदप्रमातुः शिवस्य निर्गुणत्वोपलक्षण निष्कोणबिन्दुस्वरूपता। ननु भेदप्रमातृत्वं प्रकृतेः पृथिव्या एव इति युज्यते तत्र भेदपदे जीवस्य प्रमेयत्वम् इति प्राक् प्रतिपादितं। कथमत्र भेदप्रमातृत्वं जीवस्य उच्यते अभेद प्रतिसिंहासनारोहश्च अपि अत्रैव उच्यते इति चेत् उच्यते प्रमातृत्वस्य अनुसन्धातृत्वलक्षणत्वात् चित्पदे एव मुख्यवृत्त्योपपत्तिः चैत्यपदे अनुव्याप्तिमधिकृत्य गौणवृत्त्या उपचारः इति चैत्यप्रमातृत्वं जीवस्यैव तदसमये अभेदपदीये व्यवहारे तु चैत्यस्यैव इति विवेकः। जीवदृष्ट्या क्वापि चैत्यं नास्ति, सर्वं चिन्मात्रम् एव, अतएव चैत्यमात्रं जीवस्यैव सिद्ध्यति। अधस्त्रिकोणबिन्दुवौ श्लिष्टौ जीवशिवौ वशादि चतुरस्रयुगान्वय उत्थान नागाश्र रश्म्युदगौ उदरगौ वकारादयः शकारादयश्च वर्णाः वशादयः। वशादिभिः यत् चतुरस्रयुगं वादिभिः यान्तैः चतुर्भिः वर्णैः एकं चतुरस्रं शादिभिः हान्तैः चतुर्भिर्वर्णैः अन्यचतुरस्रं तयोः चतुरस्रयोः अन्वयः श्लेषः तेन उद्भूतं यन्नागाश्रम् अष्टकोणं तदेव रश्मिचक्रं। शकारात्मनः शिवस्य शादिवर्णनिष्पन्नचतुरस्रं रश्मिचक्रं मकारात्मनः जीवस्य वादिवर्णनिष्पन्नं चतुरस्रं रश्मिचक्रं तयोः चक्रयोः यथाक्रमम् अन्तरगौ अधिष्ठातृत्वेन मध्यस्थितौ सर्गबिन्दु। ननु विसर्गबिन्दुस्वरूपौ ननु त्रिकोणात्मनः जीवस्य विसर्गरूपता बिन्दुचक्रात्मनः शिवस्य बिन्दुरूपता। त्रिकोणात्मनः जीवस्य विसर्गरूपता बिन्दुचक्रात्मनः शिवस्य बिन्दुरूपता इति विवेकः। इदानीं शकार मकारात्मनोः जीवशिवयोः ज्ञानक्रिया सुषुप्त्योर्मध्यपदे ज्ञानक्रिया जागरयोर्मध्यपदे च यथाक्रमं सन्निवेश औचित्यं व्युत्पादयति। ज्ञानक्रियात्मक सुषुप्ति विबोध मध्य विबोधमध्यः क्षमा उभयपक्षगबिन्दुसर्गौ संस्थौ क्षमा उभयपक्षगबिन्दुसर्गौ सव्यापको तदुभयस्य तदङ्गीभूतौ सव्यापकौ तदुभयस्य तदङ्गीभूतौ जागृत सुषुप्ति समवायपदेनुशक्तौ सुषुप्ति समवायपदेन शक्तौ संकोचपूर्ति परिसीम पदो भयार्था श्रीचक्रमध्य निलया त्रिपुरेश्वरी सा श्रीचक्रमध्यनिलया त्रिपुरेश्वरी सा त्रेधा विसर्ग पदमेक पदं च त्रेधा विसर्गपदमेकविधं पदं च ओ तुरीयमिति बाहु चतुष्टयाढ्या
दोस्तुरीयमिति बाहु चतुष्टयाढ्यः। व्याख्या श्वः भविष्यति। जी स्वामी। सुषुप्ति ज्ञान क्रिया सुषुप्ति बोध मध्य संस्थौ दिव्याः अस्य दिव्याः विग्रह श्रीचक्र श्रीमहात्रिपुरेश्वरी बिंदु बिंदौ कथं भाव्यते संकोच पूर्ति इति अनयोः सीमपदे उभयार्थः श्रीचक्र मध्य निलया भगवती त्रिपुरेश्वर्याः अवस्थितिः कथं सिद्ध्यति और चतुर्बाहो भगवत्याः बाहूनां भुजानां चतुर्भुजानां विसर्ग पदम एक विधम पदम च द्विविधा विसर्ग पदम और बिंदु त्रिप्रकारं विसर्गः और एक प्रकारं बिंदुः इति एभ्यः भगवत्याः चित्शक्त्यै नादात्मिकायाः चतुर्बाहूनां प्रतिपादनं कथं भवति इति श्वः अस्य प्रकरणं चलिष्यति। ओम स्तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरुचिषां कदम्बमालां विभ्राणां आपादतलं लम्बिनीं सवित्रीभिर्वाचां शशिमणिशिला वशिन्याभिस्त्वां सह जननि संचिन्तयति सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः। प्रणम्य। नमो नमः।